नमः शिवाय ध्याये नित्यं महेशं रजतगिरिनिभं चारुचंद्रावतंसं रत्नकल्पोज्ज्वलांगं परशुमृगवरावीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतं वर्गरणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबीजं निखिलभैहरं पञ्चवक्त्रं त्रिनेत्रम् ॐ नमः शिवाय सौराष्ट्रे सोमनाथं चशिशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालं ओंकारं मलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशंकरं सेतुबंधे तु रामेशं नागेशं दारुकावने वाराणस्यात् विश्वेशं त्र्यंबकं गौतमी तटे हिमालये तु केदारं घुष्मेशं च शिवालये एतानि ज्योतिर्लिंगानि सायं प्रातः पठिन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति ॐ नमः शिवाय कर्पूरगौरं करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारिविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारिविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारिविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारिविन्दे भवं भवानी सहितं नमामि कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं
हृदयारिविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि।